శ్రీవారి కళ్యాణ ఉత్సవం. కళ్యాణోత్సవం కానీ పేర్లు నమోదు చేయించుకున్నటువంటి గృహస్థులు మరియు ప్రత్యక్ష మాధ్యమంలో వీక్షిస్తున్నటువంటి గృహస్థులు వారి వారి ఇష్టదైవాన్ని మనసులో స్మరించుకుంటూ ఇప్పుడు చెప్పేటటువంటి సంకల్పాన్ని తిరిగి చెప్పవలసిందిగా కోరుతున్నాం. శ్రేయఃకాంతాయ కళ్యాణ నిధయే నిధయేర్థినాం శ్రీవేంకట నివాసాయ శ్రీనివాసాయ తే నమః. హరి ఓం. శ్రీ గోవింద గోవింద గోవింద. అస్య శ్రీ భగవతో మహాపురుషస్య మహావిష్ణోః ఆజ్ఞయా ప్రవర్తమానస్య అద్య బ్రహ్మణః ద్వితీయపరార్థే శ్వేతవరాహకల్పే వైవస్వత మన్వంతరే కలియుగే ప్రథమపాదే జంబూద్వీపే భారతవర్షే భరతఖండే శకాబ్దే మేరోః దక్షిణే పార్శ్వే అస్య దేవదేవస్య భగవతో నారాయణస్య శ్రియఃపతేః శ్రీ శ్రీనివాసస్వామినః కళ్యాణోత్సవం కర్మాంగం మమ. గృహస్థులు వారి యొక్క గోత్రాన్ని మనసులో స్మరించుకోండి. వారి పేరు, ధర్మపత్ని పేరు, కుటుంబ సభ్యుల పేరు, అందరి పేర్లు మనసులో స్మరించుకుంటూ వారి వారి కోరికల్ని, ప్రార్థనని స్వామివారికి విన్నవించుకోవాల్సింది. సహ కుటుంబానాం సహ పరివారాణాం సహ బాంధవానాం క్షేమస్థైర్య ధైర్య వీర్య విజయ అభయ ఆయుః ఆరోగ్య ఐశ్వర్యాణం అభివృద్ధ్యర్థం ఉత్తరోత్తర కైంకర్యాణం అభివృద్ధ్యర్థం శ్రీ శ్రీనివాసస్వామి కరుణ కటాక్ష వీక్షణ పరిపూర్ణ సిద్ధ్యర్థం లోకక్షేమార్థం కళ్యాణోత్సవం ఆచార్యముఖేన అహం కారయిష్యే. సర్వం శ్రీనివాసార్పణమస్తు. हरि ओम. ओम नमः सहस्रे नमः सहस्पदे नमः सखीनां पुरागाणां चक्षुषे नमो दिवै नमः पृथिव्यै सप्रभामे गोपाय एत्सभ्यः सभासदः तानिन्द्रियावदः कुरु सर्वमायुरपासदां
सर्वेभ्यः श्रीवैष्णवेभ्यो नमः। इदं ब्रह्मपुणीमहे ब्रह्मा पुनातु शुक्लां वरधरं विष्णुं शिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्ते यस्य द्रदवक्त्राद्याः पार्षद्याः परश्वतं विघ्नं निघ्नन्ति सततं विश्वक्सेनन्दमाश्री श्रोतस्मार्तादिकं कर्मनिखिलं यनसूत्रितं तस्मै समस्तवेदार्थविदे विघ्नसे नमः। श्रुतिस्मृतिनिधि पूर्णं शास्त्रकल्लोलसङ्कुलं विष्णुभक्तितकं शुद्धं वन्दे श्रीविघ्नोर्नवं प्राणानायम्याम्। ओं भूः ओं भुवः ओं स्वः ओं माः ओं जनः ओं तपः ओं सत्यम् ओं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओं आपो ज्योतिरसामृतं ब्रह्म भूर्भुवस्सुराम् अस्यां शुभदवस्य देवस्य भगवतो नारायणस्य श्रीहस्पदेवोत्तमस्य श्रीभूनीलासमेतस्य श्री श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं स्थण्डिलपरिधिपरिसनाद सर्ववृत्तन्त्रवशुद्धत्तं शान्तत्थं स्वपुण्यावाचकर्मकरिष्यन्नादो निर्विघ्नसमाप्यर्थं विश्वक्सेनाराधनं तदङ्गपूर्वे करकाराधनं करिष्ये। ओं धारासप्तशमांशेषु सरत्सरत्सुरिभूर्देषु अभोविरण्ठन् प्रतिपादिष्ये गृणं तां त्रिगं शर्मा इदमापश्वा शुद्धमा शान्ता शान्तमा शुभा शुभमा पूता पूतमा पुण्याः पुण्यतमा मेध्या मेध्यतमा मतां त्रसाः पूता ब्रह्मपवित्रेण पुता सूर्यसरस्वती आपो वायुं सर्वं विश्वाभूतान्यापः प्राणावापः पशवापो नमापों दापः सम्राडापो विराडापः स्वराडापः छन्दागुष्यापो ज्योतिगुष्यापो यजुगुष्यापः सत्यमापः सर्वा देवतापो भूर्भुवस्वरापोम् अस्मिन् कुम्भेङ्गा चरित्रावाहयामि यदेशतं वृणे सहस्रविज्ञाः पाशाविदाः पुरुत्रा तेभ्योऽनन्द्रस्वतादिविष्णुरिष्वे देवा मुञ्चन्तमतस्य वरुणमावाहयामि प्रेयसमावाहयामि रक्ताम्बरधरमावाहयामि यादस्पतिमावाहयामि वरुणाय नमः वरुणस्येदमासनं वरुणाय नमः इदं पाद्यं समर्पयामि इदमर्घ्यं समर्पयामि इदमाचमनीयं समर्पयामि यते प्लुतस्त्रोत्र्याभरणम् उपवीतपुष्पगन्धधूपदीपालङ्कारार्थाः इमे सर्वोपचाराः सर्वतीर्थलं पुण्यं पावनं सर्वकारणं विष्णुपादोद्धवं शुद्धं सर्वमङ्गलदायिन करिष्यमाण सकर्मणा निरुघ्येन समाप्यर्थं विश्वक्सेनाराधनं करिष्ये। विश्वक्सेनं च दर्बाहं शङ्खचक्रसोन्नतं ज्यापतिं सङ्केतं शुष्पर्धवाहनं पूर्वाषाढोद्भवन्त्यं दक्षिणाकमर्चेत् आग्नेयस्माद्दिदामहे त्वाश्चेदात्तम् एतत्सम्भवः वैराजन्ते स्वतन्निधत्तां वृक्षां ऋषोभ्रानां नादि यामे सान्दन्दान् दातु ओं भूः पद्माकर्णले विश्वक्सेनमावाहयामि शान्तमावाहयामि हरमावाहयामि अमितमावाहयामि तत्तत्नीं सूत्रतीमावाहयामि वामे ज्यामावाहयामि तत्तत्निकस्यक्सेनस्येदमासनं विश्वक्सेनाय नमः इदं पाद्यं समर्पयामि इदमर्घ्यं समर्पयामि इदमाचमनं समर्पयामि सर्वोपचारार्थम् अक्षतान् समर्पयामि। विश्वक्सेन स्मृता राजा भगवान् सर्वकर्मणा तस्मान्यनुभासेत कर्मणान् विघ्नशान्ति आरम्भे कर्मणान् पुष्टे विज्ञानान् परसमाप्य च कुर्यात् सपर्वारस्य विश्वक्सेनस्य पूजनं भगवद्ब्रह्मणातः पुण्यः पुण्याहं वाजयिष्ये। ओं वाच्यतां सुपुण्याहं करोमि कुरुष्वास्व प्रोक्षतमस्तु प्रजापतिप्रियतां प्रियतां भगवान् प्रजापतिः शाम्यन्तु घोराणि शाम्यन्तु वावान् शाम्यन्तु वायुदेः शुभानि वर्धन्तां वर्धन्तां शुभानि शाम्यन्तु घोराणि शाम्यन्तु वावान् शाम्यन्तु वायुदेः शुभानि वर्धन्तां वर्धन्तां शुभानि शाम्यन्तु घोराणि शाम्यन्तु वावान् शाम्यन्तु वायुदेः शुभानि वर्धन्तां वर्धन्तां शुभानि। ओं मता देवाः मन्त्रतः विष्णुचक्रमे पृथिव्याः सप्तधामिः इदं विष्णुर्चक्रमे त्रेधानि देवतौ समूढमस्य वागुंसरे त्रीणि पदाचक्रमे विष्णुर्गवादाभ्यः तदा धर्माणि धारयन्ने विष्णोः कर्माणि वसुदेतोः वृदानि वस्वसि इन्द्रस्य सखाः तद्विष्णोः परमं पदं सदा पश्यन्ति सूर्यः दिवीव चक्षुरा तदं तद्विप्रासो वन्यवोजार्ध्रवागं दत्सविन्दते विष्णोर्यत्परमं पदं द्रविणोदा द्रोणसहस्रस्य द्रविणोदा सरस्य प्रगिंसते द्रविणोदा वीरवतिषण्णो द्रविणोधारास्य दीर्घमायुः यत्पुण्यं नक्षत्रं तद्वत्कर्वीतोपविशं यदा वै सूर्यवदेति अथ नक्षत्रन्नैति यावत् सूर्यागच्छेति अत्यधिहन्यं पश्येति तावत् कुर्वीतत्कार्ये स्यात् पुण्याः यव कुरुते। ओं भूः अद्य पूर्वोक्तमिष्टायामस्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं स्थण्डिलपरिवेशनाय सर्वोत्तन्त्रविशुद्धत्तं शान्तत्वं स पुण्यावाचरणि पुण्यां ब्रवन्तोः ब्रवन्तु पुण्यां कर्मणोऽस्तु करुणा पुण्यां ब्रवन्तोः ब्रवन्तु पुण्यां कर्मणोऽस्तु करुणा पुण्यां ब्रवन्तोः ब्रवन्तु पुण्यां कर्मणोऽस्तु स्वस्तिरेन्द्रोऽध्यस्वासनः पूषाश्वेदाः स्वस्ति नस्तार्क्ष्वारिष्टनेमिः स्वस्ति न बृहस्पतिर्ददातु। ओं भूः
अतिपुराष्टायामस्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्म अंगम स्तंडिल परिवेशना श्रोतंत्र विषितम शांतत्वं सपुण्यावाचर्मणि स्वस्तिं भ्रांतो अभ्रांतो कर्मणे स्वस्ति कर्मण स्वस्तिं भ्रांतो अभ्रांतो कर्मणे स्वस्ति कर्मण स्वस्तिं भ्रांतो अभ्रांतो कर्मणे स्वस्ति वृद्ध्यास्मव्येनं सां सद्यां त्रिदेवं त्रिधेयन्नोऽस्तु अनुराधान् हविषावर्ध्यन्तः शतञ्जीवं सदस्वीराः ओं भूवतिपुराष्टायामस्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्म अंगम स्तंडिल परिवेशना श्रोतंत्र विषितम शांतत्वं सपुण्यावाचर्मणि वृद्धिं भ्रांतो अभ्रांतो कर्मरुद्धां कर्मरुद्धिं भ्रांतो अभ्रांतो कर्मरुद्धां कर्मरुद्धिं भ्रांतो अभ्रांतो कर्मरुद्धां वृद्धि समृद्धि पुण्यासमृद्धि आभोहिष्टामय भोस्तान ऊर्जेदादना महेरणाय चक्षे योपस्वतमार्दस्तस्य भार्यतेन उषतीरिव मात्रः तस्मारङ्गमाभो शिक्षया जन्मतः आभोजने धाजनः हिरण्यवर्णास्य पावकायः जातः कस्य भोजः सुन्दरः अग्निया गर्भन्धद्रविरोपास्तान् आवसग्स्याना भवन्तु पवमानस्वर्जनः पवित्रेण विदर्शिणिः यः पोता समनात्मा पणन्तमादेव जनाः पणन्तमनवाधिया पणन्त विश्वायव जातवेदः पवित्रवते पवित्रेण पुनाहिमा शुक्रेण देवदिद्यते अग्ने कृत्वा कतगम्रनु यत्ते पवित्रमक्षसि अग्ने वेदमन्तर ब्रह्मतेन पुनीमहे उभाभ्यां देवसवितः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनति देव्या गाहाति यस्यै बह्वी सर्वा विदवष्टाः ते आमनन्दसतमार्जेषु वयग्गुस्यां पतिहरीणां वैश्वानरोरसुभिर्माम्नातु मातः प्राणेने श्रामयभूः द्यावापदीपैसापयभिः ऋतावरीयज्ञे मापनीतां बृहद्भिस्वितस्रभिः वरिष्ठैर्देवनुभिः अग्ने दक्षैः पुनाहिमा येन देवा पुनता येनापो दिव्यङ्कसः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानीरध्येति ऋषिभिः संवृतकं तस्मै सरस्ते दुहे क्षीरकं सत्परमदोदकं पावमानी स्वस्तेनीः सुधगाहिपयस्तीः ऋषिभिः संवृतोऽर्थः ब्राह्मणे समृतं हितं येन देवाः पवित्रेण आत्मानं प्रदेशाः तेन सहस्रधारेण पावमान्यः पुनन्तमां प्राजापत्यं पवित्रं शतोद्यामुखं हिरण्मयं तेन ब्रह्मविदाभयं पूतं ब्रह्म पुनीमहे इन्द्रस्वनीति सहमा पुनातु सोमस्वस्त्यावरणसमीक्षाः यमो राजा प्रवणाभिः पुनात्मा जातवेदामोर्जयन्त्वा पुनातु तच्छयोरावृणीमहे गातं यज्ञाय गातं यज्ञवते दैवीः स्वस्तिरस्तनः स्वस्तिर्मानुषेभ्यः वोर्धं च गातभेषजं षण्णोऽस्तद्यपदेः षञ्चतुष्पदे ओं शान्तिः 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 प्राच्याहान्ति देवार्तिरामार्जयन्तां दक्षिणायान्ति स्मासाः पितरामार्जयन्तां प्रदेशान्ति सुगृहाः पशुवामार्जयन्तां उदेशान्तिशापोषदेव वनस्पतिमार्जयन्तां ऊर्ध्वायां यज्ञः संवत्सरो यज्ञवधर्मार्जयन्ताम् अथाधराधरैर्नागेभ्योमार्जयन्ताम् वास्तो आस्पदे प्रजानि हस्मान् स्वावेशानमिव भवानः इत्येमहे प्रजन्नो शश्वस्य दद्वदे षञ्चतुष्पदे वास्तो आस्पदे शिग्मया संसदाते सक्षिमी श्रृण्या गातमत्याः आवक्षयमतयाज्ञरुन्नो यूयं पातस्तस्तविस्तानः अमीवः वास्तो आस्पदे विश्वारूपाण्याभिषन्ने सखास सेवयेदिनः अनोरणीयान् महतो महीयानात्मा गुहायां नीतोऽस्यन्तो तमः कृतं वसति वीतशोको धातः प्रसादान् महिमानमीशुं सप्तः प्राणाः प्रभवन्ति सप्ताः सप्तार्च्य समिद सप्तजिह्वाः सप्त इमे लोकाय चरन्ति प्राणा गुहास्यां नीताः सप्त सप्त अतः समुद्रः गिरियत् सर्वे सान्दन्ते सिन्धव सर्वरूपाः वरुणान्मः सक्सेनान्मः पुनः पाद्याचं समर्पयामि वरुणान्मः सक्सेनान्मः दाभासा गुणभारं निवेदयामि ताम्बूलं समर्पयामि सुवर्णपुष्पक्षणां समर्पयामि शोभनार्थं क्षेमाय पुनरागमनाय च
నమో వెంకటేశాయ. ఓం నమో వెంకటేశాయ. ఓం భూః అతిపురోత్తిష్టాయామస్యాం శ్రీనివాసస్వామినః వైవాహికోత్సకర్మాంగం ప్రచరదేవతపూజాంచకరిష్యే. ఓం శుచీవో హవ్యా షణ్ణోనిసప్తాంతోర్జత్తాం స్వయం పరిగ్రీం తేం దాయ. నాగరాజమావాహయామి, సహశేషమావాహయామి, శేషమావాహయామి, అనంతమావాహయామి. ప్రసరదేవతాభ్యో నమః. ఇదమాసనం ఇదం పాద్యం సమర్ప్యామి, ఇదమర్ఘ్యం సమర్ప్యామి, ఇదం ఆచమనీయం సమర్ప్యామి. సర్వోపచారార్థం అక్షతాన్ సమర్పయామి. హరి ఓం. స్వస్తి నః వీతామిష్ణా భగः స్వస్తి దేవైర్నరుణः స్వస్తి పూషాం సర్వదాతనः స్వస్తి ద్యావాः పృథివీ సుచేతనాः స్వస్తయేః వాయుం బభ్రామహే సోమం స్వస్తి భువనస్య స్పతిः బృహస్పతిం సర్వగణం స్వస్తయేః స్వస్తే ఆదిత్యాసో ఓంతనः విశ్వేః దేవానోః అద్య స్వస్తేః వైశ్వానరోపసరగ్నిः స్వస్తేః దేవాः వంత్రిభువः స్వస్తేః స్వస్తి నః రుద్రः పాత్వమసः స్వస్తి మిత్రావరుణः స్వస్తి వత్తే రేవతి స్వస్తి న ఇంద్రశ్చాగ్నిశ్చ స్వస్తి నః ఇదే కృధి స్వస్తి పంథామణిచరేమ సూర్యా చంద్రమసామివ పునర్థతాఘ్నతా జానతా సంగమేమహి స్వస్తేనంతార్క్షమృష్టినేమిం మహద్దోతం వాయసం దేవతానాం అసురఘ్నమింద్రాసకం సమత్సు బృహద్యసోనాభం వారుహేమ అంహోం చామాంగిర సంజయంచ స్వస్త్యాత్రేయం మనసార్తాక్షం ప్రేతపాణశరణం ప్రపద్యే స్వస్సం బాధే శుభయన్నోస్తు శుభగం శుభం. నమో వెంకటేశాయ. నమో వెంకటేశాయ. నమో వెంకటేశాయ. నమో వెంకటేశాయ. నమో వెంకటేశాయ. నమో వెంకటేశాయ. ఋషేంద్ర పరయేతనస్తదాభయంకర ఇదం విష్ణుర్విచక్రమే త్రేధానదేవతం సమూఢమస్య వాగుం సురే విష్ణుసర్వేషామధిపతిః పరమః పురాణः పరో లోకానామిదోదాత్మన్ భవతే భాయ రక్షాబంధనముహూర్తోऽస్తి భవంతో మహాంతో న గృహ్ణन्तు.
నమో వెంకటేశాయ. నమో వెంకటేశాయ. ఋషేంద్రః పరేతనస్తస్తదా భయంకరః. శ్రియ జాత శ్రియ ఆనిర్యాయ శ్రియంబయో చరిద్రభ్యో దాది శ్రియంబసానామృతత్తమాయన్ భవంతి సత్యా సమిధాం దద్రౌః. శ్రీదేవ్యై నమః. రక్షాబంధనసమూర్తోऽస్తి భవంతో మహాంతో న గృహ్ణन्तు. సుముహూర్తోऽస్తు. స్వస్తిదా బృహస్పతిర్వృత్రః మృతోऽసి ఋషేంద్రః పరేతనస్తస్తదా భయంకరః. స్వస్తిదా విశస్పతిర్వృత్రః మృతోऽసి ఋషేంద్రః పరేతనస్తస్తదా భయంకరః. మేదినీ దేవి వసుంధరా స్యాత్ సదా దేవి వాసవీః బ్రహ్మవర్చసః పితॄణాం శ్రోత్రం చక్షుర్మనః. భూదేవ్యై నమః. రక్షాబంధనసమూర్తోऽస్తి భవంతో మహాంతో న గృహ్ణन्तు. సుముహూర్తోऽస్తు. స్వస్తిదా బృహస్పతిర్వృత్రః మృతోऽసి ఋషేంద్రః పరేతనస్తస్తదా భయంకరః. విష్ణుర్మాం రక్షతు చక్రదోర్ధ్వందనః పూర్వకం. శక్తిర్దక్షిణం పరంగరోది జీర్ణందగోదస్తాహాతి వాసుకిరంతరే స్థిరేస్త్రాः. విఘ్నో విఘ్నాయుష ప్రసాదాదింద్రభయాద్దుఃఖాద్. యమో వరుణో విక్రమాత్ కుబేరోత్క్షార్థీః. సర్వాభ్య గుణాభ్యः సమ్యక్ మనసా సర్వే రక్షन्तు. నమో వెంకటేశాయ. నమో స్వామినః. వైవాహికోత్సకర్మాంగం ఆఘార హోమకర్మ ఋషి. ఓం యతోన్వింద్రం స్తవాహాం శుద్ధం శుద్ధేన సామ్నాః శుద్ధైరుక్తైర్వాహార్ధాంశం శుద్ధాకిర్వాహాం. మై దేవాద్రవణమాజంతా మయ్యాసిరస్తమై దేవహూతి నమో వెంకటేశాయ. నమో వెంకటేశాయ. అగ్నిమశ్వత్థాధవ్యవాగం సమీగర్భాజనన్వ్యామి అభూ. దేవప్రసవ బ్రహ్మజ్ఞానం బ్రహ్మసాధిమస్త్రచ వేనాభ సబుద్ధ్యామాసవిష్టాశ్చోనుమతశివ. బ్రహ్మాణమావాహయామి ప్రజాతిమావాహయామి పితామహమావాహయామి హిరణ్యర్భావాహయామి. బ్రహ్మస్యేదనమాసనం సోమో ధేనుకం సోమర్వంతమా సోమో వీరం కర్మణిం దాతు సాధన్యం తికం సభయం పితృశ్రవణం హృదాదస్మై. సోమావాహయామి జ్ఞానమావాహయామి ఇంద్రమావాహయామి చంద్రమావాహయామి సోమస్యేదమాసనం బ్రహ్మణ్ ప్రోక్షిష్యామి. ప్రోక్షయజ్ఞం దేవతా దేవతనాగస్తేజమానోస్తు. అప్తర్హి నాగం సుధామిత్రలగస్తత్రేవం యజ్ఞం యజమాంశదేహి. ఓం ప్రోక్ష సోమ ప్రోక్షిష్యామి. ప్రోక్షయజ్ఞం దేవతా దేవతనాగస్తేజమానోస్తు. సప్తర్హి నాగం సుధామిత్రలగస్తత్రేవం యజ్ఞం యజమాంశదేహి. ఓం ప్రోక్ష పవిత్రేః స్తవ వైష్ణవ్యేస్తో యజ్ఞేః స్తవాయుభూతేస్తో విష్ణుర్మనసాభూతేస్తో యజ్ఞస్వభావనేస్థః. పరసరస పవిత్రేః స్తవ వైష్ణవ్యో దేవసవిధప్రసవనా త్వచ్ఛిద్రేణ పవిత్రేణ సూర్యస్మిరాభో దేవీరగ్రే భువగ్రే భువగ్రేం యజ్ఞం నేతాగ్రే యజ్ఞపతిం దత్త. యుష్మానింద్రౌనిత్తూర్యయుజమింద్రునిధ్వం తూర్యే ప్రోక్షదాస్త. విష్ణవే నమః. విష్ణోస్తూపోసి దక్షిణతా విష్ణోస్తూపోసి దేవేభ్యः విష్ణోస్తూపోసి. श्रुतासी घृतासी ध्रुवासी तारणासी वानस्पत्यो देवेभ्यः सन्दस्व. ब्रह्मण्णवः प्रणेष्यामि यजमानमातं मिच्छा. प्रणयज्ञं देवतावृद्ध्यत्तन्नागस्वशेषमानोऽस्तु. सप्तर्षीणागं सुधामित्रलगस्तत्रेवं यज्ञं. ऐते नमः गुस्थाः नमते नमः गुस्थाः सरस्ते नमः गुस्थाः. देवताप्रासावीः. ओं भूवतिपुरोक्तिष्ठायां स्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गम् आहारहोमान्ते स्वरमन्त्रे पर्यातृणात्तप्राश्तात्मतो देवादिवैष्णवं मोषे. ऐतेन मनस्वा नुतेन मनस्वा सरस्तेन मनस्वा
देवतप्रसव ओं मतो देवावन्तरतो विष्णुचक्रमे पृथिव्या सप्तधां विस्वाहा इदं विष्णुचक्रमे त्रयधान देवतं समूढमस्वागं श्रेय स्वाहा हिरण्यपदाचक्रमे विष्णुगोपादाभ्यः ततो धर्मान् धारयन् स्वाहा विष्णोः कर्माणि विशेतो आवृतानि विश्वसे इन्द्रस्येज्जसखा स्वाहा तद्विष्णोः परमं पदं सदा संस्वरयः दिवि वचक्षुरादग् स्वाहा तद्विप्रासो वन्यवो जार्ध्रभागं दस्सविन्दते विष्णोदित्परं पदग् स्वाहा ओं भू स्वाहा ओं भो स्वाहा ओं स्व स्वाहा ओं भूर्भुवः स्व स्वाहा ऐते नमग्रस्थाः नमते नमग्रस्थाः सरस्ते नमग्रस्थाः दिवसविदः प्रासावीः प्रजापतिस्त्रियां मुष्कयोरदात्स्वं कामस्य तृप्तिमानन्दं तस्याः अग्ने भाजेव माः मोदः प्रमोद आनन्दः मुष्कयोर्नितस्वः तृत्यैव काम्यस्य तृप्याणि दक्षिणानां प्रतिगृहे घृणाहि घृतवती सवितराधिपत्यैः पयस्वतेरन्तराशानोऽस्तु ध्रुवा दिशां विष्णुपत्निघोरास्येषा नासातो याम्नोताः कर्म निखिलं येन सूत्रदं तस्मै समस्त वेदार्थ विदे विघ्नसे नमः हृदयस्मृतिनिधे पूर्णं शास्त्रकल्लोलसङ्कुलं विष्णुभक्तदकं शुद्धं वन्दे श्रीविघ्नोर्नवम् अथ भगवतो महापुरुषस्य श्रीमदादिनारायणस्य अचिन्त्या परिविशक्त्या भ्रियमाणस्य महाजलौघस्य मध्ये परिभ्रमणानाम् अनेककोटिब्रह्माण्डानां एकतमे पृथिव्यप्तेजो वायुवाकाशाहङ्कार महदव्यक्ताख्य सप्तावृणीरावृते अस्मिन् महति ब्रह्माण्डे आधारशक्ति श्रीवराह कूर्मानन्दाष्टदिग्गजोपरि प्रतिष्ठितानाम् अतल वितल सुतल नितल प्रतल महातल सातल तलातल सप्तपातालाख्य सप्तलोकानां ऊर्ध्वभागे भूलोक भुवर्लोक सुवर्लोक महर्लोक जनोलोक तपोलोक सत्यलोकाख्य सल्लोकानां अधोभागे महानारायमाणस्य फणिराजस्य शेषस्य
सहस्रफणामणिमण्डलमण्डिते ऐरावतपुण्डरीकवामनकुमुदाञ्जन पुष्पदन्तसार्वभौम सुप्रतीकाख्याष्टदिग्दण्डसुण्डादण्डोत्तम्पिते अमरावती तेजोवती संयमनी रक्षावती सन्धमती गन्धवत्तलकावती यशोवती इत्यष्टदेवपुरी विराजिते इन्द्राग्नेयमनिरुद्यवर्णवायुग्भैरीशानाख्य अष्टलोकपालकपरिपालिते लोकालोकजलवलयिते लवणेक्षुसरासर्पितदिक्षीरशुद्धोदकाख्य सप्तार्णवपरिवृते जम्बूप्लक्षकुचक्रं च शागदान्मले पुष्कराकाख्य सप्तद्वीपद्वीपते माहेन्द्रमले सह्यदृक्तमदृक्तमद्विन्द्यपर्यात्राख्य सप्तकुलपर्वतविराजिते भारतकिंपुरुषहारीलावृतभद्राश्रकेतुकमालक कुर्वर्षाख्य नववर्षाणां मध्ये भरतवर्षे महासरोवराकार 50 योजन विस्तीर्ण भूमण्डले 1,00,000 योजन विस्तीर्ण जम्बोद्वीपे दण्डकारण्ये प्रजापति क्षेत्रे कर्मभूमौ अवंति कुरुक्षेत्रादि समभूमध्यरेखायाः पूर्वदिग्भागे श्री आदिवराह क्षेत्रे मम अनेक जन्मसु ह्य जन्मनि च एतक्षणपर्यन्तं बाल्ययौवन कौमार वार्धिकेषु रहस्य प्रकाशे च आवृत्त अनावृत्त महापातकादि समस्त दुरितक्षयार्थं दशपूर्वेषां दशावरेषां मत्तंस्यानां मातृवंश्यानां सर्वेषां पितॄणां कुम्भीपाकलोहितरामासङ्घातपकालसूत्रादि विदेभ्यो महाघोरेभ्यो नरकेभ्यः उत्तीर्य तलैश्वर्यमण्डलपर्यन्तं कतराशीर्वर्षसहस्रावसाने एकैकतिलापकृष्णक्रमेण सर्वराष्ट्रपकृतसंहितकाले श्रीहरिलोके निवासिद्ध्यर्थं त्रिगुणीकृत अग्निष्ठामत्राप्ताप्तोर्याम शान्तमनवाजपेयपौण्डरीकाश्वमेधादि शतकृतपुण्यफलावाप्त्यर्थम् आमोद प्रमोद सम्मोद वैकुण्ठाख्यलोकेषु सालोक्य सारूप्य सामीप्य सायुज्य चतुर्विधमोक्षफलसिद्ध्यर्थं परव्यूह अन्तर्यामि अर्चावतारस्वरूपऋण्वैः भृग्वादिभिर्मन्वादिभिर्दिव्यवशिष्टायुक्तगृह कन्यादानकल्पोक्त कन्यादानमहादानं करिष्ये। अस्य श्रीमदादि नारायणस्य अनेककोटिब्रह्माण्डनायकस्य अनन्तकल्याण गुणगणगाम्भीर्यस्य दिव्यमङ्गलविग्रहस्य शङ्खचक्रगदापद्माङ्कित कोटिसूर्यप्रकाशकस्य श्रीमतो वैकुण्ठनायकस्य श्रीमद्वैखानस आगमोक्तप्रकारेण आङ्गिरस बारहस्पत्य भारद्वाज त्रयार्षेय प्ररान्वित भारद्वाज गोत्रोद्भवस्य परव्यूह अन्तर्यामि अर्चावतार रूपस्य श्री महाविष्णोः परब्रह्मणो नप्त्रे आङ्गिरस बारहस्पत्य भारद्वाज त्रयार्षेय प्ररान्वित भारद्वाज गोत्रोद्भवस्य जगत्कारणभूतस्य मूलप्रकृति स्वकीयमानस्य त्रिगुणात्मकस्य गुणत्रयकर्मणो ख्यातिवशात् उत्पत्तिस्थितिलय कारणभूतस्य श्री महाविष्णोः परवासुदेवशर्मणः पौत्राय आङ्गिरस बारहस्पत्य भारद्वाज त्रयार्षेय प्ररान्वित भारद्वाज गोत्रोद्भवस्य समस्त देवतागण निकुट मकुट मणिगण विजृम्भित पादारविन्दस्य श्री महाविष्णोः आदिनारायणशर्मणः पुत्राय आङ्गिरस बारहस्पत्य भारद्वाज त्रयार्षेय प्ररान्वित भारद्वाज गोत्रोद्भवाय भक्तलोक परिपालनाय किरीटाहार केयूर दिव्याभरणभूषिताय कौस्तुभालङ्कृताय दिव्यपीताम्बरधराय निजावताराय स्वर्णगरुडवाहनारूढाय अचिन्त्य दिव्याद्भुत नित्ययौवन स्वभावलावण्य तेजो रत्नाकराय अखिल शाखाध्यायिनो श्रवणनक्षत्रे मकररासु जाताय श्री श्रीनिवासस्वामी परब्रह्मणे वराय ऋग्यजुस्सामधर्वण सकलवेदाध्यायिनीं भार्गवच्यवनाप्नुवान् आरुवैदलपञ्चार्षे प्ररान्वित भार्गवसगोत्रोद्भवीं सर्वालङ्कारवतीं स्वराङ्गना संसेवित पादारविन्दां श्री महाविष्णोः वक्षस्थलनिवासिनीं अनन्तगुणात्मिकां भृगो संकल्पतनयां भार्गवीं उत्तरफल्गुनी नक्षत्रे कन्यारासु जातायां श्री श्रीदेवी नाम्नीं इमां कन्यां वृणीद्वमे दास्यामि ऋग्यजुस्सामधर्वण सकलवेदाध्यायिनीं काश्यपावत्सारणेध्रत्रयार्षे प्रराणित काश्यपसगोत्रोद्भवीं सर्वालङ्कारवतीं सुराङ्गना संसेवित पादारविन्दां श्री महाविष्णोः अत्यन्तमनोहरीं कश्यप प्रजापतेः संकल्पतनयां
काश्यपीं रेवती नक्षत्रे मीनरासु जातायां श्रीभूदेवी नाम्नीं इमां कन्यां ऋणीत्वमे दास्यामि। कन्यां कनकसम्पन्नां कनकाभरणैरुदां दास्यामि विष्णुवे तुभ्यं ब्रह्मलोकं जिगीर्ष्या। सालङ्कृतां मां साध्वीं सुशीलाय सुमेधसे प्रेतोऽहं प्रेक्षामि सर्वकाम्यार्थसिद्धये। विश्वम्भरा विश्वरूपा साद्गुण्य सर्वदेवताः इमां कन्यां प्रदास्यामि प्रीणातु कमलापतिः। कन्यादानसमुहूर्तोऽस्ति भवन्तो महान्तो न गृह्णन्तु। सुमुहूर्तोऽस्तु।
प्रजापतिस्तोमुखं राजानुमसृजत तन्त्रयो वेद अन्वसृज्यन्त तान् हस्ते कुरुत अथ सीता सावित्री सुमङ्गलीर्यं मधोरिमाग्ं समेदवस्यत सौभाग्यमत्वै तत्त्वायादास्तं विपरेतन श्रिये जातश्रिय आनिर्याय श्रियम्बजोतिरदिभ्यो दाति श्रियम्बसानामृतत्तमायन् भवन्ति सत्या समिधां तद्रौः श्रीदेव्यै नमः माङ्गल्यधारणसमुहूर्तोऽस्ति भवन्तो महान्तो न गृह्णन्तु सुमुहूर्तोऽस्तु प्रजापतिस्त्वामुखं राजानुमसृजत तन्त्रयो वेद अन्वसृज्यन्त तान् हस्ते कुरुत अथा सीता सावित्री सुमङ्गलीर्यं मधोरिमागुं समेदवस्यत सौभाग्यमत्वे तत्त्वायादास्तं विपरेतन मेदिनी देवी वसुन्धरा स्यात् सदा देवी वासवी ब्रह्मवर्चसः पितॄणां श्रोत्रं चक्षुर्मनः भूदेव्यै नमः माङ्गल्यधारणसमुहूर्तोऽस्ति भवन्तो महान्तो न गृह्णन्तु सुमुहूर्तोऽस्तु सुप्रतिष्ठितमस्तु अतिपुरोक्तविष्टायामस्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं प्रधानहं होष्ये तिर्मणिस्वा सरस्तिर्मणिस्वा देवे तप्रथवा अग्ने तप्रथमो देवतानागं स्वहस्य प्रजां चतुमतिभाषात् तदेकं राजावरुणमनितां धेगुस्त्रीपत्रमः नरोधा स्वाहा मम्मे वर्णस्य हेमद्वाचमड्या त्वां वत्सराचके स्वाहा तत्त्वायां ब्रह्मणा वन्दमानस्दाशाः स्तेजमानो विर्भिः अहेडमानो वर्णेः बौद्धर्षिं समान आयुः प्रमोषि स्वाहा तन्नाग्नेवर्णस्य विद्वान् देवस्येडभयासिष्ठाः यजुष्ठो वनितमस्वहिषाणो विश्वाद्वेषागं च प्रमुत्य स्वाहा तन्नाग्नेयमो भवति नेतुस्वास्यावसोऽवजुष्टौ अवयक्षणवर्णगमराणुभिः मृडीगं सहो नेधि स्वाहा तमग्ने अयास्यासन्मनसायितः अयासन् हव्यमूषेयानो देहि वै जग्गु स्वाहा ओं भूस्वाहा ओं भो स्वाहा ओं स्वस्वाहा ओं भूर्भुवः स्वस्वाहा ऐतेन मुखस्थाः नमतेन मुखस्थाः सरस्तेन मुखस्थाः द्विधप्रासाभिः ओं भूतिपुरोक्तविष्टायामस्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं लाजहोमं होष्ये ऐतेन मनिस्वा नमतेन मनिस्वा सरस्तेन मनिस्वा देवतप्रसवा इमां लाजान्तराज्यमभिकार्याम् इमां लाजानापामि समृद्धिकरणान् मम तुभ्यन्तसंवरणां सदग्निरणमन्यतां यन्नार्यबभ्रूते अग्नौ लाजानावन्ति दीर्घायुरस्तरेपतिरेदन्तां ज्ञातयो मम स्वाहा उदायसा स्वायुषो दोहितेनागमृतेनोत्पद्यन्यस्य सुष्मेण दस्तामृतागम् अनु
विश्वावदत्त्वया विजं धारावदन्या इव अतिगाहे महिद्विषः इमां लाजानापामि समृद्धिकरणान् मम तुभ्यन्तसंवरणां सदग्निरणमन्यतां यन्नार्यबब्रूते अग्नौ लाजानवन्ति दीर्घायुरस्तरेपतिरेदन्तां ज्ञातयो मम स्वाहा उदायुषा स्वायुषोदो हिदेनागुमृसेनोत्पद्यन्यस्य शुष्मेण तस्थामृतागुम् अनु विश्वावदत्त्वया भुजं धारावदन्या इव अतिगाहे महिद्विषः इमां लाजानोपामि समृद्धिकरणान् मम तुभ्यन्तसंवरणां सदग्निरणमन्यतां यन्नार्यबब्रूते अग्नौ लाजानवन्ति दीर्घायुरस्तरेपतिरेदन्तां ज्ञातयो मम स्वाहा उदायुषा स्वायुषोदो हिदेनागुमृसेनोत्पद्यन्यस्य शुष्मेणोदस्थामृतागुम् अनु विश्वावदत्त्वया भुजं धारावदन्या इव अतिगाहे महिद्विषः ओं भूस्वः ओं भूस्वः ओं स्वस्वः ओं भूर्भुवः स्वः तेन मुखस्थाः तेन मुखस्थाः सरस्तेन मुखस्थाः देवतः प्रासाभिः ओं भूतपुरतिष्ठायामस्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं स्वरमन्त्रपर्यातनात् प्रास्तात्मतो दिवैष्णुं होष्ये एतेन मुनिस्वा अनुमतेन मुनिस्वा सरस्तेन मुनिस्वा देवतः ओं मतो देवाहुन्द्रतो विष्णुचक्रमे दिव्या श्रद्धां विस्वः इदं विष्णुचक्रमे त्रयधानि देवतं समोढमस्वागं श्रेय स्वः त्रीणिपदावचक्रमे विष्णुगोपादाभ्यासधर्मान् धारयन् स्वः विष्णोः कर्मानुस्थितोः वृतानुस्सेन्द्रसेजसगा स्वः तद्विष्णोः परमं पदं सदा प्रसन्सूर्यः दिव्यचक्षादग् स्वः तद्यप्रासो पुण्यवोजार्ध्रवागं तत्सविन्दते विष्णोद्यत्परं पदग् स्वः ओं भूस्वः ओं भूस्वः ओं स्वस्वः ओं भूर्भुवः स्वस्वः एतेन मुखस्थाः नुतेन मुखस्थाः सरस्तेन मुखस्थाः देवतप्रासाभिः ओं भूतपुरतिष्ठायामस्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं कर्मसाफलतं परिष्ठातन्त्रं करिष्ये ऐतेन मुनिस्सा नुतेन मुनिस्सा सरस्तेन मुनिस्वा देवतप्सुवा यदस्य कर्मणोतीतं विद्यानं निहाकरम् अग्निस्वष्टा कृतं कृतवत् स्वाहा अग्नेः ष्टगते सुदावतातेनां कामानागसमुद्रित्रे स्वाहा अग्ने स्वाहा अग्ने नदाय स्वाहा अग्ने नपते स्वाहा प्रजापते स्वाहा इंद्राय स्वाहा विश्वेभ्यो देवेभ्यो स्वाहा सर्वाभ्यो देवताभ्यो स्वाहा सर्वत्रेवादिष्टं सर्वत्रेवानाष्टं देवतमस्मै स्वाहा अग्नेः ष्टगते स्वाहा वास्तुपते नमो वास्तुपते स्वाहा जन्मात्मनाम् इन्द्राभूदग्निस्तत्पुनरः जातवेदावचिष्ये स्वाहा पुनरग्निचक्षुरात् पुनरिन्द्र बृहस्पति पुनर्मेश्वराज्वं चक्षात्मक्षो स्वाहा इष्टेभ्य स्वाहा वसिष्ठेभ्य स्वाहा बेडन्दृष्टे स्वाहा निष्कृत्यै स्वाहा द्योराध्यै स्वाहा देवेभ्य स्वाहा तनूभ्य स्वाहा वृद्ध्यै स्वाहा समृद्ध्यै स्वाहा सर्वसमृद्ध्यै स्वाहा आश्रावितमत्याश्रावितं षट्कुलमत्योक्तं च यज्ञे अतिरिक्तं कर्मणो यच्छेन्नमग्नपर्वाणि प्रज्ञेतकल्पयन् स्वाहा कदाचिद्यमान् स्वाहा यत्र मत्वान्तर्गामं किञ्चिदस्मिन् यज्ञे मन्त्रतः कर्मतो वा अने आहुत्यात् समयां सुरन्तर्पयन् देवा अवजन्तां गतेन स्वाहा स्वस्ति नेन्द्रोर्धस्वास्तनः पूषा श्वेदाः स्वस्ति नस्ताक्षरिष्णेमि स्वस्ति न बृहस्पति ददातु स्वाहा समितस्तेजोस्तेजोमय देहि स्वाहा यमस्सधि मुक्त्योर्मे बाहि स्वाहा सूर्यसधि में चक्षुर्मे बाहि स्वाहा सोमसधि में चित्तं में बाहि स्वाहा वायोर्धि में प्राणान् में बाहि स्वाहा ब्रह्मणोधि में बुद्धिं में बाहि स्वाहा सप्तते अग्ने समित सप्तैः सप्तश शब्दाम प्रियाणि सप्तहोत्राः शब्दात्वान्ति सप्तयो निरावरण स्वागतेन स्वाहा अग्निर्भुक्तं वेदिर्भुक्तं देवर्भुक्तं पृथिवीभुक्तं वोषधवनस्पतिं दर्वाशस्य भुक्तम् अग्निजीर्णं वेदजीर्णं द्योर्जीर्णं पृथिवीजीर्णं वोषधवनस्पतिं दर्वाशस्य जीर्णं स्वाहा सप्तते अग्ने समित सप्तैः सप्तश शब्दाम प्रियाणि सप्तहोत्राः सप्तधात्वान्ति सप्तयो निरावरण स्वागतेन स्वाहा प्रददान विद्वानुष्टब्देन पूर्णमाहुतिं च मनसा प्रजापते स्वाहा अग्निस्त्रिपदो वेदस्त्रिपदो देवस्त्रिपदो पृथिवीस्त्रिपदो ब्रह्माद्यास्त्रिप्यन्तां वोषधो वनस्पतिगन्धर्वासर्जत्रिप्यन्तां दक्षप्रदामः प्रविदामः साक्ष्यमस्तृप्यन्ताम् एतेन मुखस्थाः मुखस्थाः सरस्तेन मुखस्थाः देवतप्रासाभिः पवित्रमसि पवित्रं मे भूया स्वाहा पूर्णमसि पूर्णं मे भूया स्वाहा मे चेष्टाः राज्याः
दक्षिणता विष्णोः सदनमसि पश्चिमता विष्णोः सदनमसि प्राच्यां विष्णोः सदनमसि सर्वान् समूह्य ग्रन्थिं विसृज्य अद्भिः प्रोक्ष आप्यायन्त्वामिति जुहोति। आप्यायन्त्वामा भवोषधयो मृदां प्रषदय सिद्ध्यन्तां देवसदनं भूतिस्माते लभते नित्यं सर्वयज्ञकृतं भवेत्। अग्निमारुतयोद्भूतिः आदित्य सोमो नमः त्रियायुषं जमदग्नेः कश्यपस्य त्रियायुषं तद्देवानां त्रियायुषं कन्यस्य त्रियायुषं दीर्घायुत्वाज बलाज शताज शतं च वर्षे त्रियायुषं दीर्घायुत्वाज बलाज शताज शतं च वर्षे त्रियायुषम्। दीर्घायुत्वाज बलाज शताज शतं च वर्षे त्रियायुषम्। आपोहिष्टामयो भोस्तानम् ऊर्जेदादना महेरणाय चक्षे योपस्वतमारुतस्तस्य वार्यतेन उषतीरिव मातरः तस्माहरङ्गमापो सक्ष्याय जन्मथा आपो जनेधाजनः यत्तेऽग्ने तेजस्विनाहं तेजस्वी भूया समृत्येऽग्ने वर्चस्विनाहम्
विना वेङ्कटेशं ननाथो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि। हरे वेङ्कटेश प्रसीद प्रसीद। प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ।